संक्रमणम् संस्कृत संक्रमणम् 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 संस्कृत संक्रमणम् वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री प्लव चैत्र शुक्ल चतुर्थ्याः शुक्रवासरस्य तदनु एकविंशत्युत्तर द्विसहस्रतम वर्षस्य एप्रिल षोडश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाणा। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका जाह्नवी पुलवर्ति, वार्ता संपादकः श्री सामल मोहनवर्यः। अद्यतन वार्ताः। अमेरिका सर्वकारः प्रायः विंशति वर्षाणाम् अनन्तरं अफगानिस्तान देशे एकोत्तर द्विसहस्रतमे वर्षे अल्कैदा आतंकवादिनां मारणार्थं संस्थापितान् स्वीय देशस्य सर्वसैनिकान् स्वदेशं प्रति आनेतुं ह्यः निर्णयं स्वीकृतवान्। हिंदी भाषायाः विषये दक्षिण भारतीयाः, तमिल भाषायाः विषये उत्तर भारतीयाः च विरोधं कुर्वन्ति, किन्तु संस्कृतं सर्वे अंगीकुर्वन्ति इति कारणात् संस्कृत भाषां भारतस्य अधिकार भाषा रूपेण समायोजयितुं संविधानस्य निर्माता डॉक्टर अंबेडकर महोदयः प्रयत्नं कृतवान् आसीत् इति सर्वोच्च न्यायालयस्य प्रधान न्यायाधीशः श्रीमान् जस्टिस बॉबडे महोदयः ह्यः सूचितवान्। भारतस्य प्रमुख रिलायंस कर्मागारस्य अधिनेता श्रीमान् मुकेश अंबानी महोदयः मुंबई नगरे विद्यमानेभ्यः करोनया प्रपीडित रोगिभ्यः प्रायः शत टन परिमित प्राणवायुं उचित रूपेण दत्त्वा स्वीय दातृत्वं प्रदर्शयति इति महाराष्ट्रस्य नगराभिवृद्धि शाखायाः मंत्री श्रीमान् एकनाथ शिंदे महोदयः ह्यः उक्तवान्। भारते करोनायाः कारणात् अस्य मासस्य अष्टादश दिनांके संचालनीयाः नीट पीजी परीक्षाः विलंबयामः इति च केन्द्रमंत्री श्रीमान् हर्षवर्धन महोदयः ह्यः प्रकटितवान्। विजयवाटिकायाः रेलस्थानकस्य अभिवृद्धये स्वायत्तीकरणार्थं रेलवे शाखा विचिन्तयति। प्रायः नवनवति वर्षाणि यावत् स्वायत्त जनेभ्यः प्रदातुं टेंडर स्वीकरणार्थं अनतिकाले एव आह्वयिष्यति। एतेन रेलवे प्रयाणिकाः चीटिका मूल्य विषये अधिक भारं वोढुं कष्टं अनुभविष्यन्ति इति। तेलंगाणायाः खम्मं वरंगल जनपदयोः महानगरपालक निर्वाचनानि सिद्दिपेटा जड्चर्ला कोत्तूरु अच्चंपेटा नक्रेकल इत्यादीनां पुरपालक निर्वाचनानि च अस्य मासस्य त्रिंशत् दिनांके संचाल्य आगामी मे मासस्य तृतीय दिनांके फलितांशान् प्राकटयितुं निर्वाचन संचालन समितिः ह्यः निर्णयं स्वीकृतवती। एतदर्थं अद्यारभ्य नामांकन प्रक्रिया अर्थात् नॉमिनेशन्स स्वीकरणं प्रचलिष्यति इति। करोनायाः अतिव्याप्तेः कारणात् तेलंगाणायां दशमकक्षा परीक्षाः निरस्ती कुर्मः, तथैव इंटर प्रथमवर्षीय परीक्षाः निरस्तीकृत्य छात्रान् अग्रिमे वर्षे प्रवेशार्थम् अनुमतिं दद्मः। इंटर द्वितीय वर्षीय परीक्षाः विलंबयित्वा अग्रे संचालयितुं च तेलंगाणायाः विद्याशाखा ह्यः निर्णयं स्वीकृतवती इति वार्ताः। अद्यतनं सुभाषितम्। प्रत्यक्षं चानुमानं च शास्त्रं च विविधागमं त्रयं सुविधितं कार्यं धर्मशुद्धिमभीप्सताम्। अर्थात् प्रत्यक्षं अनुमानं वेदरूपशास्त्रं इत्यादिभिः प्रमाणैः एव धर्मावलम्बिनः मानवाः प्रवर्तन्ते इति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः।
तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतेन सम्भाषणेन वेदशास्त्रसंरक्षणम्।